अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। त्रिनिदाद टोबैगो देशे भारतीय समुदायं सम्बोधितवान् प्रधानमन्त्री मोदी। प्रवासि भारतीय दिवसमुपलक्ष्य गिरिमिटिया समुदायस्य सम्मानं करिष्यते इति तावत् तत्र घोषणा। प्रधानमन्त्री उक्तवान् अस्माकं गौरवभूताः अवश्यं प्रवासि भारतीयाः। प्रधानमन्त्रिणे नरेन्द्र मोदिने त्रिनिदाद टोबैगो इत्यत्र गार्ड ऑफ ऑनर इत्येतत् सैन्यसम्माननं प्रदत्तं गतम्। मन्त्रिमण्डलेन सहकृता तत्रत्या प्रधानमन्त्रिपदासीना मोदिनः स्वागतार्थं प्राप्तवती विमानपत्तनम्। अद्य द्वयोः देशयोः प्रधानमन्त्रिणोः मध्ये आयोजिता स्यात् द्विपक्षस्तरीया वार्ता। संयुक्त राज्य अमेरिका देशस्य संसदा पारितम् अभवत् बहुचर्चितं वन बिग ब्यूटिफुल इत्याख्यं विधेयकम्। तावत् संयुक्त राज्य अमेरिका देशस्य स्वतन्त्रता दिवसमुपलक्ष्य अद्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः कुर्यात् विधेयके हस्ताक्षरम्। अमरनाथयात्रायाः द्वितीयं दिनम् अद्य। तत्रत्यं भगवत्स्वरूपं साक्षात्कर्तुं पहलगामस्थलस्य नुनवान शिबिरात् गतः श्रद्धालूनां समूहः इतोपि। अथ च बर्मिंघम निकषस्पर्धायाः द्वितीये दिने भारतेन 87+500 धावनाङ्काः अर्जिताः। भारतीयदलनायकः शुभमन गिल इत्यसौ तावत् 69+200 धावनाङ्कान् समर्जितवान्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी निज 5 देशानां यात्रायाः द्वितीये चरणे त्रिनिदाद टोबैगो इत्येतस्य देशस्य राजधानीं पोर्ट ऑफ स्पेन इत्याख्यं नगरं प्राप्तवान्। पोर्ट ऑफ स्पेन इत्यत्र विमानपत्तनस्थलं प्राप्ते सति मन्त्रिमण्डलेन सहकृतः त्रिनिदाद टोबैगो इत्येतस्य प्रधानमन्त्रिपदासीना कमला परसाद बिसेसर इत्येषा प्रधानमन्त्रिणः स्वागतं विहितवती। त्रिनिदाद टोबैगो इत्यत्र प्रधानमन्त्रिणे नरेन्द्र मोदिने गार्ड ऑफ ऑनर इत्येतत् सैन्यसम्माननम् अपि प्रदत्तं गतम्। एतस्मिन् यात्रावधौ प्रधानमन्त्री मोदी त्रिनिदाद टोबैगो इत्येतस्य राष्ट्रपतिना क्रिस्टिना कार्ला कंगालु इत्यनया अथ प्रधानमन्त्रिपदासीनया कमला प्रसाद बिसेसर इत्येतया समं च संवादं साधयिष्यति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः त्रिनिदाद टोबैगो इत्यत्र सांस्कृतिक हर्षोल्लासपुरस्सरं स्वागतम् अभवत्। अत्रान्तरे प्रधानमन्त्री कलाकारान् मिलितवान्। प्रधानमन्त्री मोदी उक्तवान् यत् शताब्दीभ्यः प्राक् भारतात् अनेके जनाः त्रिनिदाद टोबैगो इत्यत्र समागताः आसन्। तेषु च अनेके साम्प्रतं त्रिनिदाद टोबैगो इत्येतस्य देशस्य प्रगतौ योगदानं कुर्वन्तः सन्ति इति। ततः परं विश्रामालयं सम्प्राप्तस्य प्रधानमन्त्रिणः मोदिनः भव्यं स्वागतं जातं। तत्र उत्साहसम्भृताः जनाः भारतमाता की जय, मोदी मोदी इत्येवं घोषं विहितवन्तः। तावत् पोर्ट ऑफ स्पेन इत्यत्र उपस्थिताः भारतीयाः उक्तवन्तः यत् प्रधानमन्त्रिणा समं मेलनं तेभ्यः स्वप्नस्य साक्षात् पूर्ति समानमिव अस्ति इति। तत्रैव प्रधानमन्त्रिणः नरेन्द्र मोदिनः अभिनन्दनार्थं समायोजिते समारोहे प्रभूतसंख्यायां भारतीयः समुदायः सहभागितां समाचरितवान्। तावत् कार्यक्रमं सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी त्रिनिदाद टोबैगो इत्येतस्य विकासे भारतीयसमुदायस्य योगदानम् अनुशंसितवान्। असौ उक्तवान् यत् भारतात् समागतः समुदायः भारतीयसभ्यतायाः सन्देशवाहकः अस्ति इति। They face hardships with hope. They meet problems with persistence.
They left the Ganga and Yamuna behind, but carried the Ramayana in their hearts. They left their soil, but not their soul. They were not just migrants. They were messengers of a timeless civilization. त्रिनिदाद टोबैगो इत्याख्यस्य देशस्य प्रधानमन्त्रिपदासीना कमला प्रसाद बिसेसर इत्येषा अपि कार्यक्रमं सम्बोधितवती अथ प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वं भृशं प्रशंसितवती। We honor revered cultural and familial bonds between our people. These bonds transcend time and distance, uniting us in a shared history and a shared future. Prime Minister Modi, you are a transformational force who has refined governance of India and positioned your country as a prominent and dominant global power. जानीयुः एव भवन्तः यद् 19 विश्वसंस्कृतसम्मेलनस्य आयोजनं नेपालदेशस्य राजधान्यां भव्यतया आयोजितम् अभवत्। अत्र अवसरे 28 संख्याकानि विविधविषयकाणि सत्राणि आयोजितं जातानि। तेषु एव सत्रेषु अन्यतमं सत्रं कुलपतीनां मेलनपरम् असिद्ध्यत्, यत्र भारतस्य 15 संस्कृतविश्वविद्यालयानां कुलपतयः केचन च विशिष्टाः विद्वांसः उपस्थिताः आसन्। एतस्मिन् सत्रे कुलपतयः तत्तुल्याः च विद्वांसः संस्कृतक्षेत्रगतसमस्याः तन्निराकरणोपायान् च विशिष्य चर्चितवन्तः। कुलपतीनां मेलनक्रमे केचन विचारविशेषाः समक्षमायाताः। तावद् विश्वसंस्कृतसम्मेलनस्य वैशिष्ट्यविषये कुलपतिभिः स्वविचाराः प्रकटिताः। हिमालय राज्यस्य क्रोडे अयं कार्यक्रमः सम्पन्नता मगात्। वस्तुतः अस्तुत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। नगाधिराजस्य सान्निध्ये यत्किमपि भवति तस्य अधिराजत्वं स्वयमेव जायते। अतः समग्रमिदं सम्मेलनं दिव्यं जातम् इति वक्तुं शक्यते। अतः अस्मिन् सम्मेलने एकः कश्चन नवः उपक्रमः स्थापितः। तत्र महिलाविदुष्यः याः सन्ति तासामपि शास्त्रार्थे मतिः गतिश्चाप्यस्ति। अतः तां गतिं समीक्ष्य अत्र महिला विदुषीणां सम्मेलनं तेषां वाक्यार्थविषये शास्त्रार्थः अभूत्। अयं कश्चन नूतनः प्रयासः नूतनम् अनुष्ठानमासीत्। तदपि साफल्यमगात् इत्यपि सन्तोषविषयः। कुलपतीनां मेलनसत्रात् परं विचारमन्थनस्वरूपं वचो विशेषं श्रीलालबहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकवर्यः विशिष्य विज्ञापितवान्। भारते या नूतना शिक्षानीतिः प्रवर्तिता वर्तते, राष्ट्रीय शिक्षानीतिः प्रवर्तिता वर्तते, तत्र संस्कृतस्य कृते भारतीयज्ञानस्य कृते महन् महत्त्वम् अधायि। अतः तस्य कथं क्रियान्वयनं क्रियताम् इति दिशा नैके कुलपतयः मिलित्वा विचारं कृतवन्तः। तस्य एकः पन्थाः निर्धारितोऽभूत्। तं पन्थानम् अनुसृत्य राष्ट्रीय शिक्षानीतिः संस्कृतसम्बलिता स्यात्। संस्कृतसम्बलिता सती स्वकीयम् उद्देश्यं लप्स्यते इत्यपि समेषाम् आकाङ्क्षा अस्ति, समेषां दृढः विश्वासः अस्ति। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर GSR कृष्णमूर्तिवर्यः अपि विश्वसंस्कृतसम्मेलनं समालक्ष्य अथ संस्कृतगतं भविष्यं च अवलम्ब्य विचारजातं स्वकं सर्वसमक्षं पुरस्कृतवान्। नेपालदेशः अस्माकं देशश्च समानरूपा एव भवन्ति। एतेषां संस्कृतयः अत्यन्तं साम्यं भजन्ति। अतः इतः पूर्वमपि अस्माकं विश्वविद्यालयैः विशेषतः तिरुपति विद्यापीठसमये तस्मिन् समये इंडो नेपाल समावेशः, इंडो नेपाल कॉन्फ्रेंस इति
विदेशराज्यालयात् मन्त्रालयात् MOU कृत्वा तादृशं कार्यक्रमं सञ्चालितवन्तः। इदं निश्चयं भवेत्, AI आगतं, AI पर संस्कृत पर AI एवं रूपेण पाठ्यांशाः निर्मेयाः भवन्ति। संस्कृतं पठ आधुनिको भव, इदं च पुनः अत्रापि भवेत् आधुनिको भव संस्कृतं पठ इति। एवम् अस्माकम् आदर्शवाक्यं भवेत् चेत् सर्वे प्रयतामहे। यदि केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडिवर्यः तावत् इतः पूर्वमेव विश्व संस्कृत सम्मेलनानुषङ्गेण अन्ताराष्ट्रिय संस्कृताध्ययन समवायस्य प्रथमाध्यक्षस्य वी राघवन वर्यस्य विशिष्टं वचनजातं स्मृतवान्। तत्स्मारं स्मारं च आधुनिकयुगे संस्कृतस्य प्रासङ्गिकतां किं वा अपेक्षिताम् अधिकाधिकोपयोगितां युद्धातङ्कवाद विरहि समाजं च अभिलक्ष्य अथ सर्वत्र शान्तिमयत्वं सम्प्रार्थ्य असौ निस्संशयं सर्वान् संस्कृतं प्रति अभिप्रेरितवान्। मैत्रीं भजत अखिलहृज्जेत्रीं, मैत्रीं भजत अखिलहृज्जेत्रीं, आत्मवदेव परानपि पश्यत, आत्मवदेव परानपि पश्यत, युद्धं त्यजत स्पर्धां त्यजत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेषु अक्रममाक्रमणं, त्यजत परेषु अक्रममाक्रमणं। जननी पृथिवी कामदुघास्ते, जननी पृथिवी कामदुघास्ते, जनको देवः सकलदयालुः, जनको देवः सकलदयालुः। दाम्यत दत्त दयध्वं, दाम्यत दत्त दयध्वं जनताः श्रेयो भूयात् सकलजनानां, श्रेयो भूयात् सकलजनानां। संस्कृतं लोकभाषा शास्त्रभाषा च नूनं तावत् संस्कृतप्रसिद्धिं हि एतां तत्र नेपालदेशे सर्वे संस्कृतप्रियाः समीक्षितवन्तः। यतः विविधसत्राणाम् अनुष्ठानक्रमे शास्त्रभाषायाः संस्कृतस्य स्वरूपं सर्वसमक्षमानेतुं तत्र शास्त्रार्थसभायाः अपि समायोजनं जातं, यत्र संस्कृतशास्त्रधुरन्धराः आचार्याः प्रतिभान्विताः युवानः च विविधशास्त्रतत्त्वानाम् आक्षेपतत्परिहारादिकम् अवलम्ब्य शास्त्रनवनीतमेव साक्षात् पुरस्कृतवन्तः। तद्वत् एवं स्वावच्छिन्न नाम विभाजकतावच्छेदकवत् वान् धर्मः नाम अभावतार्षघटत्वरूपधर्मः छिन्न अभिषेकप्रतीतिविषयतावच्छेदकं यत् तदवच्छिन्नाभिषेकप्रतीतिविषयतावच्छेदकं तद्रूपावच्छिन्नविषयताशाली निश्चयत्वव्यापिका प्रकृतानुमिति प्रतिबन्धकता तद्रूपावच्छिन्नत्वम् इति छेदकसम्बन्धयोः व्याप्यव्यापकभावे तेन सम्बन्धेन उद्देश्यतावच्छेदक धर्मयोरपि व्याप्यव्यापकभावः वैयाकरणानाम् अभिमत एव इति वैयाकरणैः अङ्गीकर्तव्यः। तत्र विश्वसंस्कृतसम्मेलने संस्कृतस्य अनेक विशिष्टपक्षाः प्रतिपदं दृष्टिं गताः। शास्त्रार्थ वाक्यार्थ कविगोष्ठी परिचर्चा सत्रादिभिः सह तत्र अष्टावधानस्वरूपं प्रदर्शयितुमपि विशिष्टं सत्रम् अनुष्ठितम् अभवत्। इह अपि युवभिः अष्टावधानस्वरूपानुगुणं स्वस्वप्रतिभा सर्वसमक्षम् उपस्थापिता। दिल्ली विश्वविद्यालये प्रोफेसर वरुण गुलाटी द्वारा विरचितस्य हिंदू थॉट इत्याख्यस्य पुस्तकस्य विमोचनं केन्द्रीयमन्त्री गजेन्द्र सिंह शेखावतः विहितवान्। अत्रावसरे असौ भारतीयसंस्कृतिम् आधृत्य उक्तवान् यत् अस्माकं ऋषयः अस्मान् वेदैः सह संयोजितवन्तः इति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।